ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಗುರುಗಳ ಆಶೀರ್ವಾದ ಪ್ರತಿಯೊಬ್ಬ ಮನುಷ್ಯನಿಗೂ ಮುಖ್ಯ ಗುರುಗಳ ಆಶೀರ್ವಾದವಿದ್ರೆ ಮನುಷ್ಯ ದೇವರನ್ನು ಕೂಡ ಪಟ್ಕೊಳ್ಬೋದು ಅಧಿಕ ಫಲ ಕೊಡುವ ಶ್ರಾವಣ ಗುರುವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ದತ್ತ ಗುರುಗಳ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರವನ್ನು ದತ್ತಾತ್ರೇಯ ಚಿನ್ಮಯಾಷ್ಟಕಂ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ ತಗೊಂಡಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದ್ರೆ ಸಹಸ್ರ ಪಟ್ಟು ಅಧಿಕ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ ದೋಷಗಳು ಪರಿಹಾರವಾಗ್ತವೆ ಸುಖ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಪಾಪ ಪರಿಹಾರವಾಗ್ತದೆ ಈ ಮಂತ್ರದ ಅರ್ಥವನ್ನು ಮೊದಲು ತಿಳ್ಕೊಳ್ವ ಆಮೇಲೆ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮಂತ್ರವನ್ನು ಅರ್ಥ ಮಾಡಿಕೊಂಡು ಅದನ್ನು ಕೇಳಿದ್ರೆ ಉತ್ತಮ ಮಂತ್ರ ಹೀಗಿದೆ ಬಾಲರೂಪಂ ಅಂದ್ರೆ ಬಾಲರೂಪವುಳ್ಳವರು ಅಂತ ಹಾಸ್ಯವದನಂ ಅಂದ್ರೆ ನಗುಮುಖವುಳ್ಳವರು ಎಂದು ಶಂಕಚಕ್ರಯುತಂ ಅಂದರೆ ಶಂಖ ಮತ್ತು ಚಕ್ರವನ್ನು ಧಾರಣೆ ಮಾಡಿರುವವರೂ ಅಂತ ಪ್ರಭುಂ ಅಂದರೆ ಶ್ರೇಷ್ಠರು ಅಂತ ಧೇನು ಸಹಿತಂ ಅಂದರೆ ಗೋವಿನ ಜೊತೆ ನಿಂತಿರುವವರು ಎಂದು ತ್ರಿಶೂಲಪಾಣಿಂ ಅಂದರೆ ಕೈಯಲ್ಲಿ ತ್ರಿಶೂಲವನ್ನು ಹಿಡಿದುಕೊಂಡಿರುವವರು ಎಂದು ಚಿನ್ಮಯಂ ಅಂದರೆ ಶ್ರೇಷ್ಠ ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನವುಳ್ಳವರೂ ಅಂತ ಪ್ರಣಮಾಮ್ಯಹಂ ಅಂದರೆ ಇಂತಹ ಶ್ರೇಷ್ಠ ಪ್ರಭುವಿಗೆ ನನ್ನ ನಮನಗಳು ಅನ್ನುವುದು ಈ ಮಂತ್ರದ ಅರ್ಥ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಇದರಲ್ಲಿ ಯಾವುದು ನರಸಿಂಹದೇವರ ಶಾಂತರೂಪ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಇಬ್ಬರು ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಚಂದ್ರವ್ವ ಬಿಂಗಿ ಚಂದ್ರವ್ವ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ದತ್ತ ಗುರುಗಳಿಗೆ ಆಧ್ಯಾತ್ಮಿಕವಾಗಿ ಎಷ್ಟು ಮುಖಗಳಿವೆ ಎ ಒಂದು ಬಿ ಎರಡು ಸಿ ಮೂರು ಡಿ ನಾಲ್ಕು ಈ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದತ್ತಾತ್ರೇಯ ಚಿನ್ಮಯ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಗುರು ದತ್ತಾತ್ರೇಯ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ओ बालरूपं <mí> हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ओ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुम् धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् ॐ बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम्